प्लांट हम्म इंडोर आचार्य ग्रीन जोन में सत्यं ज्ञानमनन्तं ब्रह्म शिवादिस्तुतं भजद्रूपं गोविन्दं तमचिन्त्यं हेतुमदोषं नमस्यामः सूत्रांशुभिस्तमांसि वस्तूनि यः परीक्षयते सजयति सात्यवतेयो हरिरनुवृत्तो न तप्रेष्ठः अथातो ब्रह्मजिज्ञासा जन्माद्यसेतः शास्त्रयोनित्वात् तत्त्वसमन्वयात् ईक्षतेर्नाशब्दम् इति सूत्रानन्तरं गौणश्चेन्नात्मशब्दात् इति षष्ठतमं सूत्रमिदं। भाष्यकाराः षष्ठतमसूत्रस्य अवतरणिका प्रधानेन व्याख्यानं कुर्वन्ति। स्यादेतत् वाच्यत्वेन ईक्षतः पुरुषः सगुणो अस्ति तत्र गृहीतशक्तयो वेदाः शुद्धे पूर्णे वाच्यलक्षणया पर्यवस्येयुः इति चेत् तत्राह गौणश्चेन्नात्मशब्दात् इति। पूर्वं किं समर्थितं पूर्वस्मिन् सूत्रे ईक्षतेः ब्रह्म अवाच्यं न इति समर्थितं, नाम वाच्यं शब्दवाच्यमिति। तदुपरि पुनः प्रश्नः भवति, वाच्यत्वेन ईक्षितः पुरुषः सगुणो अस्तु इति। अभिप्रायः पूर्वं ब्रह्मणः भवद्भिः वाच्यत्वं समर्थितम्, अशब्दम् इत्यादि वाक्यं कार्त्स्नेन अशब्दम् इत्यादि व्याख्यानमपि कृतं। परन्तु ब्रह्मद्वैविध्यमस्ति, तत्र सगुणब्रह्म इति अस्ति। सगुणब्रह्मणि वाच्यत्वेन ईक्षितृत्वम् अङ्गीक्रियते। वेदाः अपि तत्रैव गृहीतशक्तयः, नाम वेदानां तद्घटिकीभूतपदानां वाक्यानां च सम्बन्धः तत्रैव गृहीतः, सगुणे एव इत्यर्थः। अपरं ब्रह्म अस्ति शुद्धं। शुद्धे पूर्णे वाच्यत्वं नास्ति, किन्तु लक्षणया वेदप्रतिपादनं भवति। एवं रीत्या प्रश्नः क्रियते। पश्यतु, वाक्यम् अस्ति वाच्यत्वेन ईक्षितः पुरुषः सगुणो अस्तु तत्र गृहीतशक्तयो वेदाः शुद्धे पूर्णे गौणश्चेन्नात्मशब्दात् इति षष्ठतमसूत्रस्य भाष्यकारैः अवतरणिका उक्ता। स्यादेतत् इत्यनेन वाक्येन अभिप्रायस्तु एवमस्ति, ब्रह्मद्वैविध्यम् अङ्गीकृतं, सगुणः निर्गुणश्च इति। तत्र सगुणे ब्रह्मणि वाच्यत्वेन ईक्षणीयत्वमस्तु, नाम शुद्धस्तु पूर्णः, नाम शुद्धं ब्रह्म यत् तत्र वाच्यलक्षणया पर्यवस्ति वेदाः इति वाक्यमस्ति। गृहीतशक्तयो वेदाः शुद्धे ब्रह्मणि वाच्यलक्षणया पर्यवस्येयुः इत्यस्य अभिप्रायः कः इत्युक्ते, वेदाः सर्वे सगुणमेव वचनवृत्त्या वदन्ति, निर्गुणं ब्रह्म लक्षणया प्रतिपादयन्ति इत्येव तस्य अभिप्रायः। एवं पूर्वपक्षः, तस्य उत्तरं सूत्रकारैः गौणश्चेन्न आत्मशब्दात् इत्यनेन उक्तमस्ति। अस्य अर्थः, वाच्यत्वेन दृष्टः असौ पुरुषः असौ सत्वोपाधिकः न भवेत्। सत्व उपाधिक इत्युक्ते गौणः न भवेत् इत्यर्थः। वाच्यत्वेन दृष्टः निर्गुण एव भवेत्। कारणं तस्य आत्मशब्दात्। श्रुतौ आत्मशब्दः श्रूयते,
पश्यतु आत्मैव इदमग्र आसीत् पुरुषविधः इति वाजसनेके वाक्यमस्ति। एवम् आत्मा वा इदम एक एव अग्र आसीत् नान्यत् किञ्चित् मिषत् स ईक्षत लोकान्नुसृज इति ऐतरेयके च सृष्टेः पूर्वस्य पुरुषस्य आत्मशब्देन अभिधानात्। वाजसनेके ऐतरेयके च सृष्टेः पूर्वं कश्चन पुरुषः आसीत् इति उच्यते। तं पुरुषम् आत्मशब्देन वेदेषु व्यवहारः दृश्यते। तं पुरुषं व्यवहरन्ति, आत्मशब्देन व्यवहरन्ति। तस्य शब्दस्य पूर्णे ब्रह्मणि मुख्य वृत्तता प्राक् अभानि तस्य पुरुषस्य तस्य शब्दस्य इत्युक्ते सृष्टेः पूर्वं यः पुरुषशब्द आत्मशब्देन कथितः वेदेषु तस्य शब्दस्य आत्मशब्दस्य पूर्णे ब्रह्मणि नाम पूर्वोक्तरीत्या शुद्धे ब्रह्मणि मुख्यवृत्तता प्रागभानि। मुख्यवृत्तत्वं नाम मुख्यसम्बन्धः, वृत्तिर्नाम सम्बन्धः, मुख्यसम्बन्धः प्रागेव उपपादितः अस्ति। वदन्ति तत्तत्त्वविदस्तत्तत्त्वं यज्ञानमव्ययं वदन्ति तत्तत्त्वविदः तत्त्वं यज्ञानमव्ययम् ब्रह्मेति परमात्मेति भगवानिति शब्दते। शुद्धे महाविभूताख्ये परे ब्रह्मणि शब्दते। मैत्रेय भगवच्छब्दः सर्वकारणकारणे। भागवतवाक्यमिदं श्रीमद्भागवते वर्तते। ब्रह्मा इति परमात्मा इति च भगवान् इति च शब्दाः विष्णुवाचकाः, शुद्धब्रह्मवाचकाः। एवञ्च एतादृशशब्दानां तद्वाचकत्वं स्मृत्ये सिद्धं। स्मृति नाम पौरुषे ग्रन्थसिद्धम्। एवञ्च प्रकृते पूर्णस्य शुद्धस्य एव वाच्यता वक्तव्या, न सगुणस्य वाच्यता। न हि अवाच्यः शब्दितुं शक्यः। यदि ब्रह्म अवाच्य एव स्यात् शब्दितुं न शक्यः स्यात्, परन्तु शब्दितुं शक्यः सः, शब्देन वेद्यः न स्यात्। एवं षष्ठतमसूत्रस्य आशयः अस्माभिः अवगन्तव्यः। सप्तमसूत्रस्य व्याख्यानं भवति। सप्तमसूत्रम् इदं तन्निष्ठस्य मोक्षोपदेशात् इति सूत्रं। व्याख्यानं वर्तते चतुर्षु न इत्यनुवर्तते। चतुर्षु न इत्यनुवर्तते इत्यस्य अभिप्रायः कः? अत्र अस्मिन् अधिकरणे ईक्षतेर्नाशब्दमिति प्रथमं सूत्रं, गौणश्चेन्नात्मशब्दात् इति द्वितीयं सूत्रं किल। गौणश्चेन् ईक्षतेर्नाशब्दं गौणश्चेन्नात्मशब्दात् इति। तदनन्तरं तन्निष्ठस्य मोक्षोपदेशात् इति वर्तते। किमस्ति तत्? एवं चतुर्षु इत्येव वर्तते किल तत्रापि। चतुर्षु न इति पदद्वयस्य अनुवृत्तिरिति भाति। अथवा प्रिंट किमपि मिस्टेक् इति वा द्रष्टव्यं। चतुर्षु न इति अनुवर्तते तैतरीयके असद्वा उत्तरत्र तैतरीयके इति अस्ति। अत्र तैतरीयके असद्वा इदमग्रासीत् ततो वै सदजायत तदात्मानं स्वयमकुरुत इत्यारभ्य यदा ह्येवैष एतस्मिन् अदृश्ये अनात्मे अनुरुक्ते निलयने
अभयं प्रतिष्ठां विन्दते अथसो भयं गतो भवति यदा ह्येवैष एतस्मिन् उदरमन्तरं कुरुते अथ तस्य भयं भवति इति तैत्तरीयकश्रुतौ अस्ति इति प्रपञ्चातीते वेदवाच्ये विश्वकर्तरि तस्मिन् ब्रह्मणि परिनिष्ठितस्य विमुक्तिकथनात् न सः गौणः इत्यर्थः। इदानीं पूर्वपक्षकाले किमुक्तं? वेदवचनवाच्यः गौण एव इति पूर्वपक्षकाले उक्तं। सिद्धान्तः एवं वर्तते, एवम् उच्यते, तैत्तरीयकश्रुतौ असद्वा एतमग्र आसीत् इत्यत्र प्रपञ्चातीते प्रपञ्चात् भिन्ने वेदवाच्ये विश्वकर्तरि तस्मिन् परब्रह्मणि परिनिष्ठितः भवति नाम उपासकस्य भक्तिमतः पुरुषस्य मोक्षः भवति इति कथ्यते। एवञ्च गौणात्मनि परिनिष्ठितस्य मोक्षः न भवति किल? भवति वा? कस्मिन् परिनिष्ठितः मुक्तो भवति? शुद्धात्मनि वेदवाच्ये विश्वकर्तरि परिनिष्ठितः परब्रह्मणि परिनिष्ठितः भवति चेत् मोक्षः भवति, मुक्तिर्भवति, न गौणः। तस्य गौणत्वे तद्भक्तस्य मुक्तिं न ब्रूयात्। तस्य गौणत्वे नाम प्रकृते गौणं ब्रह्म उच्यते चेत् गौणब्रह्मणि भक्तिकरणस्य भक्तस्यापि मुक्तिः न स्यात्, न ब्रूयात् इत्यर्थः। वेदः न ब्रूयात्। निर्गुणः परमात्मा तस्य अनुवृत्त्या मोक्षः स्मर्यते। निर्गुणः परमात्मा यः वर्तते तस्य अनुवृत्त्या नाम तत्सेवया मोक्षः स्मर्यते। कुत्र? हरिर्हि निर्गुणः साक्षात् पुरुषः प्रकृतेः परः स सर्वदृक् उपद्रष्टा तं भजन् निर्गुणो भवेत्। पश्यतु, हरिः निर्गुणः साक्षात् निर्गुणः, प्रकृतेः परः पुरुषः, प्रकृति सकाशात् विलक्षणः पुरुषः, प्रकृतेः सकाशात्, स सर्वदृक् सर्वज्ञः, तस्य उपद्रष्टा तं भजन् सर्वदृक् उपद्रष्टा अपि वर्तते, तं भजन् जीवात्मा निर्गुणो भवेत् इत्यर्थः। निर्गुणो भवेत् ಅಂದ್ರೆ ಹಾಗಭಿಪ್ರಾಯ। ಅವಗತಂ ವಾ? एवं रीत्या सप्तमसूत्रस्य व्याख्यानं भाष्यकारैः कृतम्। अष्टमसूत्रस्य हेयत्वावचनाच्च इति वर्तते। अग्रिमपाठे हेयत्वावचनाच्च इति पठामः। एतेषां सूत्राणां मध्ये पाठनमध्ये संशयः भवति चेत् पृच्छेताम्।